सदाशिवसमारंभां श्रीकंठाचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्परां सदाशिवमनन्तं च श्रीकण्ठं पुनरम्बिकां गुहं विष्णुं च धातारं गुरून् सप्त समाश्रये। अवकाशं दत्तवद्भ्यः श्री वेंकटेश्वर वेद विश्वविद्यालय कार्यकर्तृभ्यः कुलपति महाभागेभ्यः तदनुसृत्य कुलसचिवादि संकाय प्रमुख वर्येभ्यश्च मम धन्यवादान् नमस्कारान् च उक्त्वा यथामति शैवागमेषु उक्तविषयेषु षडध्व तथा पृथिव्यादि 37 तत्त्वानां विषयमधिकृत्य किञ्चित् प्रस्तौमि। शब्दात्मकश्चापि तथार्थरूपैः गम्यः त्रिभिश्च अध्वभिरेक एव। शिवः चिदानन्दमयः अध्वकर्ता मनोरथान्नः सफलीकरोतु। एवं वयं जानीमः अस्माकं वैदिके ये मताः सन्ति, ये वास्तविक मोक्षं प्रददाति ते एव मताः अत्युत्कृष्टाः इति। एवमेव मतेषु शैवागम संप्रदायोक्त सिद्धांत शैव मतमपि अति प्राचीनं। तत्र तु ज्ञानपादेषु 4 पादाः सन्ति। ज्ञानयोगक्रियाचर्याख्याः आगमेषु तेषु ज्ञानपादेषु बहवः विषयाः प्रोक्ताः। पति पशु पाशविषयाः तेषां ज्ञानं प्राप्तुम् अध्वा इति एकः उच्यते। अध्वा नाम मार्गः इति। अत्र शैवागमे कला तत्व भुवन वर्ण पद मंत्राः इति षडध्व मार्गाः उक्ताः। तेषु मार्गेषु आत्मा ज्ञानं प्राप्य तं मार्गम् अनुसृत्य उपरि उपरि गच्छति इति अस्माभिः ज्ञायते। तत् षडध्व मध्ये प्रथमं तु कलाध्वा उच्यते। शान्त्यतीतकला, शान्तिकला, विद्याकला, प्रतिष्ठाकला, निवृत्तिकला इति। द्वितीयं तत्त्वाध्वा इति। तत्त्वानि 37 तत्त्वानि शैवमते प्रोक्तानि। एवं परमेश्वरः 37 तत्त्वातीतः इति 37 तत्त्वाधिक तत्त्वानाम् उपरि स्थित शिवतत्त्वे ते वसति, सः वसति इति। एवं शिवतत्त्व प्रभृति पृथ्वी तत्त्वपर्यन्तं 37 तत्त्वानि उक्तानि शैवमते। एवं तृतीयं भुवनाध्वा इति। एवं 24,200 भुवनानि सन्ति इति। तुरीयं वर्णाध्वा इति। 51 वर्णानि उच्यन्ते। पंचमं पदाध्वा इति। 81 पदानि अथवा 490 पदानि इति उच्यन्ते। पक्षद्वयं वर्तेते। मंत्राध्वा 11 मंत्राः इति। एवं तु वयं सर्वेपि इदं मनुष्य जन्म प्राप्तवतः वयं अंतिम मार्गं
अन्तिमस्थानमेव अस्माकं मुख्यं लक्ष्यं भवति। तत् लक्ष्यम् अनुसृत्य एव वयं सर्वे कार्यं कुर्वाणः सन्तः। एवं दैवभक्ति वा भवतु, ज्ञानपुस्तकानां पठनं वा भवतु, एवं तु सिद्धान्तमतप्रचारं वा पठनं वा भवतु एवं च चतुर्विंशत्यधिक 200 भुवनानि प्रधानतया उच्यन्ते। भुवनेषु एवं पृथ्वी तत्वे 800 भुवनानि उच्यन्ते। एवं एतेषु भुवनेषु बहूनि अंडचराचराणि भवन्ति। एवं अंडचराचरेषु बहवः प्रपञ्चाः सन्ति। एवं बहुषु प्रपञ्चेषु बहूनि लोकानि सन्ति। वयं जानीमः अतल वितल सुतल रसातल तलातलादि लोकाः सन्ति इति। भूलोक भुवर्लोक महर्लोक जनोलोक तपोलोक सत्यलोकाः सन्ति इति। एवं वयं भूलोके भवामः इति। एवं अधः अतल वितल सुतल रसातल तलातलादि पातालपर्यन्तं लोकाः सन्ति इति। एवं पुराणेषु वा भवतु, आगमेषु वा भवतु, वेदेषु वा भवतु इदं स्पष्टतया उक्तम् अस्ति, भुवनानि सन्ति इति। एवं लोकानि सन्ति इति। एवं दुर्लभं मनुष्यजन्म इति उक्तत्वात् मनुष्यजन्म प्राप्तवतः सर्वेपि तदनन्तरम् एवं द्रविडभाषायां शिवपुराणम् इति एकमस्ति। तत्र तु उच्यते புல்லாகி பூடாய் புழுவாய் மரமாகி பல்விருகமாகி பறவையாய் பாம்பாகி கல்லாய் மனிதராய் பேயாய் கணங்களாய் வல்லசுராய் முனிவராய் தேவராய் இதி। एवं 14 जन्म भवति इति। एवं 480 योनिजाः सन्ति इति अस्माकम्। एवं जन्म मनुष्य जन्म प्राप्तवतां सर्वेषामपि उन्नतस्थानं प्राप्तुम् अस्माकं यागाः उक्ताः। एवं यागफलं तु स्वर्गादयः इति। एवं उपरि उपरि गन्तुम् एवं लोकानि एवं पृथ्वी तत्वे 800 भुवनानि सन्ति। एवं वयं भुवनेषु मध्ये अंडचराचराणि, अंडचराचरेषु मध्ये प्रपंचानि, प्रपंचेषु एवं लोकानि वयं सर्वे भूलोके भवामः। पुण्य पाप कर्मवशात् अधः गच्छामः अथवा भुवर्लोकं प्रति गच्छामः। तदनन्तरम् उपरि उपरि गच्छामः। एवं तु एतानि तत्त्वानि एवं ये सन्ति पृथ्वी तत्वे ते अप्तत्वं प्रति गच्छन्ति। अप्तत्वे ये भवन्ति ते तदनन्तर तत्त्वं प्रति गच्छन्ति। एवं अस्माकं पृथिव्यः तेजो वायुवाकाशाः इति उक्ताः। एवं पृथिवी तु पंच इति। एवं पंचकोशाः अस्माकं उक्तमस्ति। अन्नमय प्राणमय मनोमय विज्ञानमय आनंदमय कोशाः इति। एवं अस्माकं पृथ्वी स्वरूपम् इदं तत्त्वम् उपरितः जलतत्त्वात् आगतम् इति अथवा पृथ्वी तत्त्वानन्तरं जलतत्त्वं प्रति गच्छति इति। एवं पृथ्वी तत्त्वे पृथ्वी आपः तेजः वायुः आकाशम् इति 4 पृथ्वी तत्त्वे अन्यानि 4 सन्ति इति। एवमेव जलतत्त्वेपि जलेपि पुनः एवं आकाशात् वायुः, वायोरग्निः, अग्नेरापः, अद्य पृथिवी, पृथिव्या ओषधयः इति वेदोक्तवचनात् एवं पृथिव्यां ये ते सन्ति। तदनन्तरं ते
उपरितन अप्तत्वं प्रति गच्छति। एवं ये जीवाः सन्ति आत्मा इति उच्यते। आत्मा तु शिवतत्त्वं प्रति गच्छति चेत्, उपरि उपरि गच्छति चेत् तदेव परम मोक्षं, जनन मरण शृंखला रहित मोक्षम् इति मोक्षः इति उच्यते शैवमते। एतदर्थमेव एतानि तत्त्वानि, एतानि भुवनानि, एताः कलाः, एवं कला तत्त्व भुवन वर्ण पद मन्त्राः इति षडध्वानः उक्ताः शैवमते। एवं षडध्व विषये शान्त्यतीत कला तत्त्व भुवन वर्ण पद मन्त्राः उच्यन्ते। एवमेव शान्तिकला तत्त्व भुवन वर्ण पद मन्त्राः, विद्याकला तत्त्व भुवन वर्ण पद मन्त्राः, प्रतिष्ठा कला तत्त्व भुवन वर्ण पद मन्त्राः, निवृत्ति कला तत्त्व भुवन वर्ण पद मन्त्राः इति उच्यन्ते। एवं शान्त्यतीत कलायां द्वितत्त्वानि, 15 भुवनानि, 16 वर्णाः, एकं पदं, 3 मन्त्राः च वर्तन्ते। शान्तिकलायां तु तत्त्वत्रयं, 3 तत्त्वानि, 18 भुवनानि, वर्णत्रयं, 3 वर्णः, 12 पदानि, मन्त्रद्वयं च वर्तन्ते। विद्याकलायां 7 तत्त्वानि, एवं 37 तत्त्वानि इत्यत्र विद्याकलायां 7 तत्त्वानि, 27 भुवनानि, 7 वर्णाः, 21 पदानि, 2 मन्त्राः च वर्तन्ते। प्रतिष्ठाकलायां 24 तत्त्वानि, 56 भुवनानि, 24 वर्णानि, 32 पदानि, 2 मन्त्राश्च वर्तन्ते। निवृत्तिकलायां एकं तत्त्वं, 800 भुवनानि, एकं तत्त्वं नाम निवृत्तिकलायां पृथ्वी तत्त्वमिति, 800 भुवनानि, एकवर्णः, एकमेव वर्णं, 28 पदानि, 2 मन्त्राश्च वर्तन्ते। एवं शान्त्यतीतादिषु कलादिषु प्रत्येकेषु विशेषांशाः लक्षणानि च शैवमते उक्ताः। एवं 37 तत्त्वानि अस्माभिः उच्यते शिवतत्त्व प्रभृति पृथ्वी तत्त्व पर्यन्तम्। एवं एतानि तत्त्वानि प्रथमं तु आत्मतत्त्वं, विद्यातत्त्वं, शिवतत्त्वम् इति त्रिविधानि तत्त्वानि। तेषु आत्मतत्त्वेषु यथा पृथिव्यः तेजो वायुवाकाशाख्यानि भूतानि 5, शब्द स्पर्श रूप रस गन्धाख्यानि तन्मात्राणि 5, श्रोत्र त्वक्चक्षुर्जिह्वा घ्राणाख्यानि ज्ञानेन्द्रियाणि 5, मनोबुद्ध्यहंकार चित्ताख्यम् अंतःकरण चतुष्टयम् आहत्य 24 तत्त्वमपि आत्मतत्त्वम् इति। ये अशुद्ध तत्त्वम् इति उच्यते, भोग्यकाण्डम् इति च। विद्यातत्त्वं तु यथा कालो कालतत्त्वं, नियतितत्त्वं, कलातत्त्वं, विद्यातत्त्वं, रागतत्त्वं, पुरुषतत्त्वं, मायातत्त्वं च 7 तत्त्वानि। विद्यातत्त्वम् इति शुद्धाशुद्धतत्त्वम् इति, तत्त्वस्य शुद्धाशुद्धतत्त्वम् इति भोगकाण्डम् इति। प्रथमं तु भोग्यकाण्डं, द्वितीयं तु भोगकाण्डम् इति। शिवतत्त्वं तु यथा शुद्धविद्यातत्त्वम् इति, शुद्धविद्येश्वर सादाख्य शक्ति शिवतत्त्वं च इति 5 तत्त्वानि। आहत्य शिवतत्त्वं, शक्तितत्त्वं, शुद्धविद्यातत्त्वं, ईश्वरतत्त्वम् इति आहत्य तत्त्वपञ्चकमपि शिवतत्त्वमिति, शुद्धतत्त्वम् इति प्रेरककाण्डम् इति च उच्यते। आहत्य 37 तत्त्वानि अथवा 37 तत्त्वानि उक्तानि। एवं एते विषयाः शैवागमेषु सिद्धान्तसारावली इत्यादिषु ग्रन्थेषु स्पष्टतया उक्तमासीत्। शिवतत्त्वात् शक्तितत्त्वम् उत्पद्यते, शक्तितत्त्वात् सदाशिवतत्त्वम् उत्पद्यते, सदाशिवतत्त्वात् ईश्वरतत्त्वम् उत्पद्यते, ईश्वरतत्त्वात् शुद्धविद्यातत्त्वम्,
उत्पद्यते। शिवतत्व शिव शक्ति सदाशिव ईश्वर शुद्ध विद्या इति पंचतत्वानि शुद्धतत्वानि इति एतेषां एवं शुद्ध विद्या तत्वात् माया तत्वम् उच्यते। माया तत्वम् उत्पद्यते। मायातः कलातत्वं कालतत्वं नियति पुरुषतत्वानि पुनः कलातः विद्याराग प्रकृतितत्वानि उत्पद्यन्ते। प्रकृतितत्वात् गुणतत्वं गुणतत्वात् बुद्धितत्वं बुद्धितत्वात् अहङ्कारतत्वं अहङ्कारात् त्रैविध्यम् अहङ्कारः सात्विक अहङ्कारः राजस अहङ्कारः तामस अहङ्कारः इति अहङ्कारतत्वं वर्तन्ते। एवं सात्विक अहङ्कारात् श्रोत्र चक्षु जिह्वा घ्राणाख्यानि ज्ञानेन्द्रियाणि मनश्च उत्पद्यन्ते। एवं राजस अहङ्कारात् वाक्पाणिपाद पायूपस्थाख्यानि कर्मेन्द्रियाणि तत्वानि उत्पद्यन्ते। एवं तामस अहङ्कारात् शब्द स्पर्श रूप रसगन्धाः पंचतन्मात्राः ततः पृथिव्यप्तेजो वायुवाकाशादयः पंचभूतानि च वायुवाकाशादि पंचभूतानि च उत्पद्यन्ते। एवं शैवागमेषु 37 तत्वानाम् उत्पत्ति प्रकारः उक्तः। एवं एतेषु तत्वेषु अंतर्गताः 24,200 भुवनाः अथवा अंतर्गतानि भुवनानि सन्ति। एवं 51 वर्णानि एवं पदानि पदमन्त्राः इति पदानि प्रत्येकस्य पदम् उच्यते। पदानि एवं तु ओम इत्यादि प्रणवपूर्वक पंचब्रह्म षडंग मूलमन्त्राः इति 11 मन्त्राः अपि शैवमते उक्तमासीत्। एवं बहुषु मतेषु एतानि तत्वानि उक्तानि एव। एवं सांख्यादिषु मतेषु 25 तत्वानि उक्तानि, किन्तु शैवमते शैवागमोक्त सिद्धांत शैवशास्त्रे मते 37 तत्वानि प्रतिपादितानि। एवं मोक्षं तु शैवागमोक्त रीत्या येषां तु जनन मरण श्रृंखला नास्ति तेषा तदेव मोक्षम् इति सर्वेषाम् एवमेव स्यात्। एवं तु स्वर्गः नरकः इति मार्गाः न मोक्षप्रदायकाः। स्वर्गं तु अपूर्वम् इति फलं फल प्रयोजनात् स्वर्गं लभ्यते इति। एवं ततः स्वर्गे निवासः भविष्यति इति। एवमेव पुण्यपापवशात् एवं प्रारब्धम् आगामि संचितम् इति पुण्यपापवशात् स्वर्गप्राप्तिः नरकप्राप्तिः संभविष्यति इति। एवं एतानि तत्वानि भूलोके एवं पृथ्वीतत्वे ये सन्ति तेषां तु उपरि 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 तेषां पुण्यवशात् वा पापवशात् वा शिवतत्वं प्रति ये गच्छन्ति तेषां जनन मरण श्रृंखला रहित मोक्षः इति। किन्तु अस्माकं मते ज्ञानेन न मोक्षः इति उच्यते। न मोक्षः, दीक्षया एव मोक्षः। एवं सर्वेषु आगमेषु एवमेव नियमः अस्ति। सालोक सामीप सारूप सायुज्यादि मोक्ष चतुष्टयम् उच्यते। एवं शैवमते समयादि दीक्षायुक्तानां समय दीक्षायुक्तानां सालोक प्राप्तिः, विशेष दीक्षायुक्तानां सामीप प्राप्तिः, निर्वाण दीक्षायुक्तानां सारूप प्राप्तिः, एवं आचार्यभिषेक सप्त संस्कारयुक्तानां तु सायुज्य प्राप्तिः इति। तदेव जननमन दीक्षा एव निरंतर मोक्ष साधनम् इति शैवागममतं। तदर्थं एतानि तत्वानि अत्यावश्यकानि इति उक्त्वा अवकाशं दत्तवद्भ्यः सर्वेभ्यः धन्यवादान् उक्त्वा विरमामि। संदेह सामान्य विशेष दीक्षा
निर्वाणदीक्षा आचार्योभिषेकः इति एवं शिखाच्छेदनं विषुमशोधनम् इत्यस्त्राभिषेकः इति भवतु तत्र ये दीक्षां कुर्वन्ति ते एव तत्र मोक्षं प्राप्नुवन्ति स्त्रीणां कथं भवति स्त्रीणामपि दीक्षा अस्ति स्त्रीणामपि दीक्षा अस्ति स्त्रीणाम् एवं तु ब्रह्मक्षत्रिय कारणागमे नित्यार्चना विधि पटले कारणागमे अस्ति अयं श्लोकः ब्रह्मक्षत्रिय विच्छूद्राः दीक्षिताश्च प्रवेशकाः अन्यदपि वचनं वदामि शङ्का स्यात् आत्मार्थयजनं कुर्यात् न कुर्याश्च परार्थकमिति एवं आगमिकानां सम्प्रदाये आत्मार्थपूजा परार्थपूजा इति पूजाद्वैविध्यं वर्तते एवं तु आत्मार्थपूजा सर्वैः कर्तव्यम् एवं ये सन्ति मानवाः तेषां सर्वेषामपि दैवभक्तिभवितव्या एवं आलयं गत्वा देवतानां दर्शनं कर्तव्यं गृहे नित्याराधनं कर्तव्यम् अस्माकं सर्वेषामपि शिवपूजादिकं पंचायतन पूजा इत्यादि पूजाः सन्ति एव इत्यादयः पूजाः सन्ति एव अतः पूजा अपि आत्मार्थ पूजा सर्वैः कर्तव्या एवं परार्थ पूजा आदिशैवेनैव कर्तव्या कर्षणादि प्रतिष्ठान्तम् आदिशैवेन कारयेत् न त्वन्यस्य विप्रस्य राजा राष्ट्रं च नश्यति इति कारणागम श्लोकः अतः एवं तु सर्वेषां ये जन्म प्राप्तवतां सर्वेषां दीक्षा अस्ति एव एका कथा उच्यते एवं चिदंबर क्षेत्रे पूर्वं तु उमापति शिवाचार्याः इति प्रसिद्धः महन्तः सन्ति एवं तु वर्ष एवं 700 वर्षात् पूर्वम् अथवा सहस्रवर्षात् पूर्वं ते मठाधीशाः शैव मठाधीशाः एकः रजकः एवं आलये कार्यं कुर्वाणः सन्तः एवं तु देवतामूर्तीनां वस्त्रशौचनात् तेषां ज्ञानं प्राप्तम् अतः सः आगत्य तं प्रति उमापति शिवाचार्यं प्रति आगत्य एवं तु मम दीक्षां ददातु इति प्रार्थितवान् सः ज्ञानदृष्ट्या दृष्ट्वा ते ज्ञानं प्राप्तवान् इति ज्ञात्वा तस्मिन्नेव क्षणे दीक्षां दत्तवान् सः शिवलोकं प्रति गतवान् तत् श्रुत्वा तस्य पत्नी भवन्तः जानन्ति एव इयं कथा पत्नी देशाधिपतिं गत्वा सकाशे गत्वा एवं तु मम भर्ता अस्ति रजकः तं किमपि कृतवान् इति सन्यासी किमपि कृतवान् इति ते महान्तः राजगुरवः सः राजा आगतः आलयं प्रति सः प्रदक्षिणं कुर्वाणः सन्तः एवं तत् पृष्ठभागे पश्चिमभागे सन्ति सः उमापति शिवाचार्यः राजा तु तं द्रष्टुम् अपसव्यमार्गेण गतवान् एवं उत्तरभागे यत् गोमुखमस्ति तत्र उभयोः मेलनं जातं सः प्रार्थितवान् एवं तु एषा स्त्री आगतवती इति तद्दृष्ट्वा सः तस्य ज्ञानं आगतमासीत् अतः एव मोक्षः दत्तः मया इति एवं तु कथं वा वयं ज्ञातुं शक्नुमः इति तत्र तु अहं न जानामि तत् तुम्बचेडि एन्न पेर् तत् गोमुखे एकः वृक्षविशेषः अस्ति एवं तत् अस्ति इति गणपतेः तत् मम तुम्बचेडि एन्न मम पेर् तुम्बपूचेडि तुम्बचेट्टेन तुम्बचेट्टु इति तेलुगु मध्ये एवं तु सः वृक्षः अस्ति चेट्टु अस्ति इति तद् पश्यति यत् गोमुखात् यत् अभिषिक्तजलम् आगतं ततः तत् वृक्षविशेषः अपि ज्ञानं प्राप्तः झटित्येव एतत् स्वीकृत्य तत् स्वर्णपात्रे निक्षिप्य तत् ज्ञानदृष्ट्या दृष्टवान् झटित्येव एकं स्वर्णविमानम् आगतं तत् आत्मा तत्
आत्मा शिवलोकं प्रति गतम् इति तत् दृष्ट्वा सर्वैः ज्ञातम् एवमेव तस्य रजकस्यापि जातम् इति। अतः एवं तु काले अपि मोक्षं दातुं सद्यो निर्वाणमोक्षः, असद्यो निर्वाणमोक्षः, साक्षी दीक्षा, एवं मानसी दीक्षा, मंत्रदीक्षा, स्पर्शदीक्षा इति हौद्री दीक्षायाः विधानं तु षट् अस्ति। एवं तु एवं बहवः विषयाः एवं दीक्षया एव मोक्षः न तु ज्ञानेन। मैक् तत्त्वानि उक्तानि खलु तत्र षट्त्रिंशत् 37 तत्त्वानि उक्तानि। 37 तत्त्वतः मोक्षमिति उक्तम्। षट्त्रिंशत् तत्त्वातीतानामपि मोक्षः। एवं तु शिवतत्त्वं शैवसिद्धान्ते मोक्षद्वयमस्ति वा? नास्ति। मार्गः वदामि। मार्गद्वयमस्ति वा? अस्माकं तु अस्मिन्नेव विश्वविद्यालये अस्मिन्नेव नास्ति, पार्श्वे विश्वविद्यालये मार्गद्वयम् अस्ति। तत् उपरि उपरि गन्तुम् एकं तु स्टेप्स् अस्ति, सोपानमस्ति, अन्यत् अस्ति लिफ्ट् अस्ति। एवमेव तत्त्वानां पृथ्वीतत्त्वात् जलतत्त्वं, जलतत्त्वात् उपरि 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 शक्तितत्त्वपर्यन्तं, शक्तितत्त्वात् शिवतत्त्वपर्यन्तं गमनम् इति एकः मार्गः। अन्यः मार्गः दीक्षया। दीक्षा यस्य जातं तस्य तु पृथ्वीतत्त्वात् साक्षात् शिवतत्त्वं प्रति स आत्मा गच्छति इति। आत्म एव शरीरं तु अनित्यम्, आत्म एव नित्यम्, आत्मा न अनित्यम्, आत्मा नित्यवस्तु। अतः आत्मनः मोक्षं तु दीक्षया एव भविष्यति इति। शरीरस्य कदापि ज्ञानं न भविष्यति, आत्मना एव। वदतु। भूलोकात् स आत्मा भुवर्लोकम्। अहं लौकिकविषये उदाहरणं वदामि तदेव। एवमेव अनेन मार्गेण येषां प्रीतिः अस्ति ते गन्तुं शक्नुवन्ति, किन्तु अयं मार्गः समीचीनः मार्गः झटित्येव। तत् 30 फ्लोर्स् अस्ति, प्रतिदिनं उपरि गत्वा 37 फ्लोर्स् भवति अत्र। एवं प्रतिदिनम् उपरि गन्तुं शक्यते। नास्ति मम तु तावत् आशा नास्ति, झटित्येव गन्तुं मम आशा अस्ति, लिफ्ट् प्रति गच्छति। एवमेव अयमपि मार्गः। एवं मार्गाः मोक्षप्रदायकाः मार्गाः बहवः सन्ति इति आरम्भे एव उक्तवान्। अतः अयम् एकः मार्गः। एवं तत्त्वानाम् अतीते तत्त्वानां पृथिवीतत्त्वात् शिवतत्त्वपर्यन्तमेव गन्तुमेव मार्गः आवश्यकः। एवं दीक्षया अयं मार्गः सुलभतमः भविष्यति। जीवात्मा मरणानन्तरं गच्छति वा? तत्त्वतः जीवात्मा मरणानन्तरं गच्छति वा? नो चेत् तत्र आत्मनः मरणं नास्ति एव। आत्मा नित्यवस्तु किल। एवं तु आत्मनः उत्क्रान्तिः भवति खलु। आत्मनः उत्क्रान्तिः भवति। इतः उत्क्रान्तिः नाम इदं शरीरात् अस्मात् शरीरात् उत्कत्य बहिः गच्छति। तदेव अहम् उक्तवान्। पुल्लागि पूडायि पुळुवायि मरमागि तदेव गच्छति खलु। तदेव उत्क्रान्तिमार्गः इति भवति। विशिष्टाद्वैतमते अस्ति। तद्वत् अत्रापि एवं मनुष्यात् तदनन्तरं दैवपदं प्रति गन्तुं शक्नोति आत्मा। एवं ऋषिपदं गन्तुं, ऋषितः दैवपदं, दैवपदात् उपरि उपरि ब्रह्मपदं, विष्णुपदं, तदनन्तरं किमपि वा देवतानां पदं, किमपि एवं पदानि बहूनि सन्ति, गन्तुं शक्नोति आत्मा। प्राणिनां एवं गो इत्यादीनां कथं गो इत्यादयः मोक्षं प्राप्तुं सर्वेषां जीवराशीनां सर्वेषां 84 లక్షల జీవరాశులు అన్నిటికీ మోక్షం కావలసినదే, జ్ఞానం. अस्माकं मते विनत विविध भूत व्रात रक्षैक दीक्षे
ఏవం 84 లక్షల యోని రాశులు ఉన్నటువంటి జీవరాశులు ఆత్మలు కూడా తన యొక్క పుణ్యపాపవశాత్తు తర్వాత ఉన్నటువంటి స్థానాన్ని పొందుతుంది. ఆ స్థానం పొందిన తర్వాత ఉపరి వచ్చిన తర్వాత నేను తమిళ్లో ఒక శ్లోకం అంటే 14 విధంగా దీన్ని శైవ పురాణంలో విభజించారు. దాన్ని అంటే గ్రాస్ నుంచి ప్రారంభించి దైవ పదం వరకు అలా విభజించి ఒక్కొక్క పదాన్ని వాళ్ళ యొక్క పుణ్యపాపవశాత్తు పైకి వెళ్తూ ఉంటుంది ఈ ఆత్మ. స్త్రీణాం విషయే అపి అస్తి. స్త్రీణాం విషయే తేషా దీక్షాం అస్తి. స్త్రీణాం విషये अपि दीक्षा अस्ति. आचार्य विषय एवम् आचार्य विषयकः दम्पतीनामेव क्रियते अस्माभिः. विवाहानन्तरमेव क्रियते. एवं समयविशेष दीक्षा क्रियते. दम्पतीनामेव आचार्य विषयकः क्रियते. अतः तासामपि भवति. अस्तु, धन्यवादाः. एवं शैवे तु बहवः शैवमतं तु अतिविस्तृतम् आसीत्. तत्र वामशैवं, लाकुलशैवं, काश्मीरशैवं, दक्षिणशैवं, कापालिकशैवं, एवं वीरशैवम् इत्यादीनि मतानि बहूनि सन्ति. तत्र सिद्धान्तशैवः अपि एकं मतम्. एवं कारणागमे तन्त्रावतार पटले अयं श्लोकः अन्तिमश्लोकः अस्ति. एवं वदामि. एवं शैवं पाशुपतं सोमं लाकुलं च चतुर्विधं तेषु शैवं परं सौम्यं रौद्रं पाशुपतादिकं शैवं पुनश्चतुर्वेदं वामदक्षिणमेव च सिद्धान्तं मिश्रं चैव सिद्धान्तं तेषु सिद्धान्तमुत्तमम् इति कारणागमे तन्त्रावतार इति पटले अन्तिमश्लोकाः सन्ति. तेषु सिद्धान्तम् उत्तमम् इति शैवमतेषु सिद्धान्तशैवः उत्तमशैवः इति.